holy Vedas are the bedrock of our immortal culture and eternal wisdom. Veda literally means knowledge of the highest order and of the absolute level. Yajurveda is one among the four Vedas, and the Taittiriya Krishna Yajurveda is one branch of the same. This particular Veda Shakha, a Vedic branch, is known for its profound meaning and tantalizingly elevating musical pattern. The crest jewel of Krishna Yajurveda is the most revered Rudradhyaya, which pays glorious tributes to the Lord Rudra. Namaka and Chamaka, the two chapters of this Adhyaya, fully describe the mutual relationship between the God and the devotee. Namaka, the first part, describes the all-pervading cosmic form of Rudra, which can only be matched with the Vishwarupa Sandarshana of Bhagavad Gita, while Namaka, the second part, invokes the great God Rudra for physical, mental, cultural and spiritual benefits. Here, for the first time, this great Vedic text is tuned to Shruti and buttressed in a beautiful rendering. This in turn has enriched the profundity of meaning and meditative moods. And especially, this rendering is breathless in nature and it's the first of its kind. And hence, the devotee will be having equally beneficial rendering, musical quality and involvement. And so, we think that this is a unique experiment worthwhile to preserve. Shri Gurubhyo Namaha Harihi Om. Om Namo Bhagavate Rudraya. Om Namaste Rudra Manyava Utota Ishave Namaha. Namaste Astu Dhanvane Bahubhya Mutate Namaha. Yata Ishu Shivatama Shivam Babhuvate Dhanuhu. Shivasha Ravya Yata Vatayano Rudra Mrdaya. Yate Rudra Shiva Tanura Ghora Papakashini. Tayanastanubashantamaya Girishanta Bhijakashihi. Yamishum Girishanta Haste Bibharshastave. Shivangiritratang Kurumahigunsi Purushanjagat. Shive Navachasa Tva Girishachha Vadamasi. Yatha Nassaruva Mijjagada Yakshmagun Sumana Asat. Adhyavocha Dadhi Vakta Prathamo Daivyo Bhishak. Ahidishcha Sarva Anjambhayan Sarva Aschayatu Dhanyaha. Asau Yastamro Aruna Uta Babhrusu Mangalaha. Ye che magum rudra abhito dikshu shrita sahastra sho vaisha gum hedai mahe. Asau yo vasarpati nilagrivo vilokitaha. Utainam gopa adrushan adrushan udaharyaha. Utainam vishva bhuta nisadrushto mridayatinaha. Namo astu nilagrivaya sahasrakshaya midhushe. Atho ye asya sattva nohante bhyo karannavaha. Pramuncha dhanva nastva mubhayorartniyorjyam. Yascha te hasta isha vapparata bhagavo vapa. Avatatya dhanustva gum sahasrakshashate shudhe. Nishirya Shalyanam Mukha Shivona Sumana Bhava. Vijyanta Dukka Pardino Vishalyo Banavagum Uta. Aneshan Nasyeshava Abhurasya Nishangati. Yate Hetirmi Dushta Mahaste Babhuvate Dhanuhu. Tayasman Vishvatasvama Yakshmaya Paribhuja. Namaste astvayudhaya natataya dhrishnave. Ubhabhya mutate namo bahubhyanta vadhanvane. Parite dhanvano kheti rasman vrnaktu vishvataka. Athoya ishudhistavare asmannidhe hitam. Namaste astu bhagavan vishveshvaraya mahadevaya tryambakaya tripurantakaya trikagnikalaya kalagni rudraya nilakanthaya sarveshvaraya sadashivaya shankaraya mrutyunjayaya shriman mahadevaya namaha.
नमो हिरण्यभागवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विषीमते पथीनां पतये नमो नमो बभ्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्रायाततापिने क्षेत्राणां पतये नमो नमः सूताया हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाया क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिनकाव्याधिनां पतये नमो नमः ककुभाय निषङ्गिणे एस्तेनानां पतये नमो नमो निषङ्गिण इषु धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमस्त्रकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छ भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विध्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नम स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नम सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारे एभ्यश्च वो नमो नमः पुञ्जिष्टे एभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च
नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्जाय च नमो याम्याय च क्षेम्याय च नमः उरुवर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णेशवे चायुधिने च नमस्त्वायुधाय च सुधन्वने च नमस्त्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वै शन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे बधाय च दूरे बधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्ज्याय च वार्ज्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्ज्याय चालाद्याय च नमः शष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदय्याय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता एषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मा रोमो एषाम् किञ्चनाममत् या ते रुद्रशिवा तनूः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्त्रिधि क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुराजजे पिता तदश्चामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानोऽवधीः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः
वीरान् मानो रुद्रभामितो बधीर्ह विष्पन्तो तमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्रमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यधा च न शर्म यच्छद्विबर्हाः स्तुहि श्रुतं गर्त सदयुवानं मृगन्न भीममुपहत्नुमुग्रम् मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमीढ्वस्तोकायतनयाय मृडया मीढुष्टमशिवतमशिवो नः सुमना भवा परमे वृक्षायुधं निधाय कृत्तिं वसा न आचर पिनाकं बिभ्रदागही विकिरिद विलोकित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोज्ञमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् तेषागुं सहस्रयो जने वधन्वानि तन्मसि अस्मिन्महत्यर्णवे एन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा आश्चर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथिरक्षय ऐलभृदा यव्युधः ये तीर्थानि प्रचरन्ति सृकाबन्तो निषङ्गिणः ये वनान्युपसर्पन्ति तेभ्यो वृष्टिरुदाचते ये ग्राम्यानुपसर्पन्ति तेभ्यो व्युष्टिमुपासते य एतावन्तश्च भूयागुंसश्च दिशो रुद्राभितस्थिरे तेषागुं सहस्रयो जने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि येषामन्नं वातो वर्षविषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृळयन्तु ते यन्द्विष्मो यश्च नो द्वेष्टितं वोजं भेदधामि ॐ अग्ना विष्णु सजोषसेमा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मगोजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परूपुंषि च मे शरीराणि च मे जैष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे
विनोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुगं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लृप्तं च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मेऽनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसू ूश्च मे सीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मेऽन्नं च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवारा आश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च म आपश्च मे विरुधश्च म ओषधयश्च मे कृष्टपच्यं च मे कृष्टपच्यं च मे ग्राम्या श्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे भरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मेदाभ्यश्च मेधिपतिश्च म उपागुंशुश्च मेऽन्तर्यामश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतु
ग्रहाश्च मेति ग्राह्याश्च महेन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माघेन्द्रश्च आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे घारियोजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णीयाश्च मे सृचश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्च माधवनीयश्च म आग्नीध्वं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मेव भृथश्च मे स्वकाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मेऽश्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरी रङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृक् च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतुश्च मे व्रत च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्र्यविश्च मे त्र्यवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्ठवाच्च मे पष्ठौही च म उक्षा च मे वशा च मर्षभश्च मे वेहश्च मे नड्वा च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पता घृश्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मकेकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविगुंशतिश्च मे त्रयोविगुंशतिश्च मे पञ्चविगुंशतिश्च मे सप्तविगुंशतिश्च मे नवविगुंशतिश्च म एकत्रिगुंशच्च मे त्रयस्त्रिगुंशच्च मे चतस्रश्च मेऽष्टौ च मे द्वादश च मे षोडश च मे विगुंशतिश्च मे चतुर्विगुंशतिश्च मेऽष्टाविगुंशतिश्च मे द्वात्रिगुंशच्च मे षट्त्रिगुंशच्च मे चत्वारिगुंशच्च मे चतुश्चत्वारिगुंशच्च मेऽष्टाचत्वारिगुंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्च चाधिपतिश्च ॐ इडादे बहूर्मनुर्यज्ञनीर्बृहस्पतिरुक्ता मदानिशगुंसिषद्विश्वे देवाः सूक्तवाचः पृथिवीमातर्मा माहिदुंसीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीम् देवेभ्यो वाचमुद्यासगुंशुश्रूषेण्या आम् मनुष्येभ्यस्तम् मा देवा अवन्तु भायै पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः
Purusha Sukta is a great hymn of creation. It also signifies the cosmic sacrifice. The uniqueness of this particular sukta is, it is found in all the four Vedas. It's in the Rig Veda, Yajur Veda, Shukla Yajur Veda, Samaveda, and even in some portions of the Aranyakas also. Thus, this itself is a great testimony of the significance of Purusha Sukta. Purusha Sukta is the creation hymn and also the hymn of sacrifice as we have understood. However, it also panegyrically glorifies the greatness of Narayana, the Parama Purusha. Purusha literally means Puri Shete Iti Purushaha, he who is dwelling in our body, the very soul, the very Atman itself. And in the other way, Purusha Sukta is the song of the Atman, that is the song celestial. And in this particular Sukta, we have the invocation of Vishnu, who is all-pervading, omnipresent and omnipotent. And by sacrificing his own self, the Lord has created this world. Hence, the world is his embodiment and he is one with the world, or else the world itself is the Lord. So we have to respect this world. In this way, Purusha Sukta has told us about the Jagat Jiveshwara Yoga. It means the Lord, the individual soul and the universe. Thus, this Trinity has to be always lodged securely in our mind and we have to meditate on this aspect. Om Sahasrashirsha Purushaka Sahasraksha Sahasrapat Sabhumim Vishvato Vratva Atyatishthaddashangulam Purusha Evedagum Sarvam Yadbhutan Yaccha Bhavyam Utamritatvasyeshanaha Yadannenatirohati Etavanasya Mahiva Ato Jayagushcha Purushaha Pado Osya Vishva Bhutani Tripadasya Amritan Divi Tripadurdhva Udait Purushaha Pado Osyeha Bhavat Punaha Tato Vishvam Vyakramat Sashananashane Abhi Tasma Advirada Jayata Virajo Adhipurushaka Sajato Atyarichyata Paschad Bhumimatho Puraka Yat Purushena Havisha Deva Yajnamatanvata Vasanto Asya Sidajyam Grishma Yidma Sharadhavihi Saptasya Samparidhayaka Trisapta Samidhah Krutaha Deva Yajyajnantan Vadaha Abadhnan Purusham Pashum Tai Yajyam Varhishi Praukshan Purusham Jatavagrataha Tena Deva Ayajanta Sadhyarushayaschaye Tasma Adyajnat Sarubhutaha Samhritam Prishadajyam Pashudistagishchakreva yavyanu Aranyan gramyaschaye Tasma adyajnat sarubhutaka Richasamani jajnire Chandagunsi jajnire Tasma atu Yajustasma dajajata Tasma dashva ajayanta Yekecho bhayadataha Gavoha jajnire tasma atu Tasma ajata ajavayaha Yat purusham vyadadhuhu Katidha vyakalpayan Mukhankimasya kauvahu Kavurupada buchyete Brahmano osya mukhamasit Bahurajanyah krutaha Urutadasya yadvaishyaha Padbhyagum shudro ajayata Chandramamanaso jataha Chakshu suryo ajayata Mukhadindrascha agnischa Pranadvayurajayata Nabhya asidantariksham Shirshnodyau samavartata
पद्भ्याम् भूमिर्दिश श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाघमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाघमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते यदाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिषाणा अमुम् मनिषाणा सर्वम् मनिषाणा ॐ तच्छञ्योरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। श्री सूक्त इज वन ऑफ दि खिल सूक्तास इन द ऋग्वेद हाउएवर इट इज वेरी फेमस एंड दिस पर्टिकुलर सूक्त हैज सेवरल रीडिंग्स टू हियर वी हैव फॉलोड वन ऑफ दि ऑथेंटिक वर्शंस एंड दिस वर्शन इज डिवाइड ऑफ मेनी इंटरपोलेशंस। श्री सूक्त लिटरली मीन्स दि हिम ऑफ गॉडेस प्रॉस्पेरिटी। गॉडेस प्रॉस्पेरिटी ऑल्सो सिग्निफाइज ब्यूटी माइट पवर वैलर सेंसिटिविटी एंड ग्लोरी। Shri is not confined to riches alone. It is extended to all glories and all walks of life. Om Hiranyavarnam Harinim Suvarnarajatasrajam Chandram Hiranmayim Lakshmin Jatavedo Mahabaha Tam Mahabaha Jatavedo Lakshmimanapagabiniim यस्याम् हिरण्यम् विन्देयङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमुपह्वये श्रीर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकारामार्द्राञ्ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् त्वाभिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये अलक्ष्मीर्मे नश्यताम् त्वाम् वृणे
आदित्यवर्णे तपसोदि जातो वनस्पतिस्तव वृक्षोथ बिल्वक तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देव सखः कीर्तिश्च मणिना सखा प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलाञ्ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिञ्च सर्वान् निर्णुद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्री श्रियतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्पिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽष्ट्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत् पद्मानने पद्मऊरु पद्माक्षी पद्मसंभवे त्वं मा भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामाश्च देहि मे ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् Narayana Sutta is a panegyric hymn in respect of Narayana. Narayana, another form of Lord Vishnu, represents the way of water. The way of water is no way different from the way of the elixir of life, the rasa. So Narasya Ayanam or Narasya Ayanam is Narayana. Narayana also signifies blood or all the body fluids in our body. Some of the important informations connected with blood circulation and heart. पद्मकोश प्रतीकाशिकं हृदयं चाप्य अधोमुखं अधोनिष्ट्या वितस्यान्ते नाभ्याम् उपरितिष्ठति नीलतोयद मध्यस्ताद् विद्युल्लेखेव भस्वर तस्या शिखाया मध्ये परमात्मा व्यवस्थितः पद्मकोश प्रतीकाशिकं हृदयं चाप्य अधोमुखं दि हार्ट इज इन द फॉर्म ऑफ ए लोटस बर्ड एंड इट इज इन द इन्वर्टेड पोजिशन अधोनिष्ट्या वितस्यान्ते नाभ्याम् उपरितिष्ठति इट्स जस्ट 10 inches above the navel portion. Santadagam sirabhistu lambatya kosha sannibham. It's always protected by sheaths and it is covered by veins and arteries. Tasyante susharagam sukshmam tasmin sarvam pratishtitam. In this particular heart, we have right auricle, left auricle, right ventricle and left ventricle. So we have many portions. Santapaiti swam deham apada talamastakaha. The whole body is heated and the body temperature is properly maintained by virtue of the blood circulation and so on. Narayana Sutta is equally important for its concept of Hridayam, which literally means Hrit Ayam
or disease the essence of our soul, the immortal Atman itself. And Narayana Sutta is frequently used as the Mantra Pushpam for the Rigvedic Puja also. So in Narayana Sutta, we have at a time something connected with blood circulation and heart, and also the glorious aspects of the soul and the great tribute towards the Lord Narayana. Om Sahasrashirsham Devam Vishvaksham Vishvashambhuvam Vishvan Narayanam Devam Aksharam Paramam Padam Vishvatah Paraman Nityam Vishvan Narayanagum Harim Vishvamevedam Purushastad Vishvamupajivati Patim Vishvastyatmeshwaragum Shastvatagum Shivamachyutam Narayanam Mahajneyam Vishvatmanam Parayanam Narayana Paro Jyotiratma Narayana Paraha Narayana Param Brahma Tattvam Narayana Paraha Narayana Paro Dhyata Dhyanam Narayana Paraha Yaccha Kinchit Jagat Sarvam Drishyate Shruyate Piva Antar Bahishcha Tat Sarvam Vyapya Narayana Sthitaha Anantam Avyayam Kavigum Samudrentam Vishvashambhuvam Padmakosha Pratikashagum Hridayam Chapyadho Mukham Adho Nishtyavitastyam Tenabhyamuparitishthati Jvalamala Kulam Bhati Vishvasyayatanam Mahat Santatagum Shilabhistulam Vatyakosha Sannibham Tasyante Sushiragum Sukshmantasmin Sarvam Pratishthitam Tasya Madhye Mahanagnir Vishvarchir Vishvato Mukhah Sogra Bhugvibhajam Tishthannaharamajarah Kavih Tiriya Gurdhvamadhashyayi Rashpayastasya Santata Santapayatisvan Dehamapadatalamastagah Tasya Madhye Vanhishikha Aniyo Ordhva Vyavasthitaha Neelato Yadamadhyasthad Vidyullekhe Vabhasvara Nivarashuka Vattanvi Peetabha Asvatyanupama Tasya Ashikhaya Madhye Parama Atma Vyavasthitaha Sabrahma Sashivasaha Rissendras Soksharah Paramaswarat Om Narayanaya Vidmahe Vasudevaya Dhimahi Tanno Vishnu Prachodayat Durga Sutta is found in the Krishna Yajurveda's Aranyaka, and in this particular Aranyaka, Durga is equated with the flames of the mystic fire. Mystic fire or the Agni is often equated with Shiva and Rudra. The furious form of Agni is termed as Rudra, while the calm and polite form of Agni is equated with Shiva. Hence, the consort of Shiva Rudra is the Durga Devi. And Durga Devi is equated with the flames of the mystic fire. The seven flames represent the seven matrikas also. And hence, Durga, the goddess who dispels the difficulties of the devotees, is invoked in this great hymn. Om Jata Vedase Sunava Maso Mamarati Yato Nidahati Vedaha Sanaf Parishadati Durga Nivishpa Nabe Vasindhundhuritat Yagnihi Tamagni Varnantapasajvalantim Vairochanim Karma Phaleshu Jushtam Durgan Devi Gumsharanamaham Prapadye Sutarasitarase Namaha
अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवातो कायतनया यशयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्दनावादुरितातिपर्षी अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यभिता तनूना ऋतनाजितगुंसगमानमुग्रमग्निगुंहुवेम परमात्सधस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सी स्वाञ्चाग्ने तनुवं पिप्रजस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवे इन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसा नो वैष्णवील्लोक इहमादयन्ताम् ॐ कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् Mantrapushpam literally means a handful of holy mantras. Mantras is a set of sacred words set to mystic vibrations by virtue of which supernatural results can be obtained on meditation. Hence, it is defined as Mananath Trayate Iti Mantraha. The present portion of Mantrapushpam belongs to the Ajuraranyaka and forms a portion of the famed Aruna Prashna. This hymn is especially known for its tranquility and musical meditative tune. It drives home the value of water, the elixir of life. Here, the life-enriching water is equated with the myriad facets of the universal entities, and at every instance it is stressed that he who knows the essence of water will be knowing the essence of everything. It also throws light on the concept of rasa, the essence of all, and sees who knows the secret of this. Yopam pushpam veda, pushpavan prajavan pashuman bhavati, chandrababa apam pushpam, pushpavan prajavan pashuman bhavati, ya evam veda, योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद
आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनम् वेद आयतनवान् भवति चंद्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनम् वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनम् वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनम् वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनम् वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनम् वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनम् वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनम् वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो ओप्सुनावम् प्रतिष्ठिताम् वेद प्रत्येव तिष्ठति ॐ शान्तिः शान्तिः शान्तिः।